माण्डूक्योपनिषत् ॐमित्येतदक्षरमिदगुं सर्वं तस्योपव्याख्यानं भूतं भवद्भविष्यदिति सर्वमोङ्कार एव यच्चान्यत्रिकालातीतं तदप्योङ्कार सर्वं हेतत ब्रह्मा अयम् आत्मा ब्रह्मा सो यमात्मा चतुष्पात जागरितस्थानो महि प्रज्ञया सप्तांगे कोन विम्शति मुखा स्थूलभक वैश्वानर प्रथमः पादः प्रज्ञः सप्ताङ्ग एकोनविंशतिमुखः प्रविविक्तभुक् तैजसो द्वितीयः पादः यत्र सुप्तो न कञ्चन कामं कामयते न कञ्चन स्वप्नं पश्यति तत् सुषुप्तस्थान एकीभूतः प्रज्ञानघन एवानन्दमयोह्यानन्दभुक् चेतोमुखः प्राज्ञस्तृतीयः पादः एष सर्वेश्वर एष सर्वज्ञ एषोऽन्तर्याम्येष योनिः सर्वस्य प्रभवाप्यौ हि भूतानाम् नान्तः प्रज्ञं न बहिः प्रज्ञं नोभयतः प्रज्ञं न प्रज्ञानघनं न प्रज्ञं नाप्रज्ञम् अदृष्टमव्यवहार्यमग्राह्यमलक्षणमचिन्त्यम् अव्यपदेश्यमेकात्मप्रत्ययसारम् प्रपञ्चोपशमं शान्तं शिवमद्वैतं च दुर्धं मन्यन्ते स आत्मा स विज्ञेयः पादा मात्रा मात्राश्च पादा अकार उकारो मकार इति जागरितस्थानो वैश्वानरोकारः प्रथमा मात्रा आप्तेरादिमत्त्वाद्वा आप्नोति हवै सर्वान् कामानादिश्च भवति य एवं वेदा स्वप्नस्थानः तैजस उकारो द्वितीया मात्रा उत्कर्षादुभयत्वाद्वा उत्कर्षति हवै ज्ञानसन्ततिं समानश्च भवति नास्या ब्रह्मवित्कुले भवति य एवं वेदा सुषुप्तस्थानः प्राज्ञो मकारस्तृतीया मात्रा मितेरपीतेर्वामिनोति ह वा इदं सर्वमपीतिश्च भवति य एवं वेदा अमात्रश्चतुर्थो व्यवहार्यः प्रपञ्चोपशमः शिवोद्वैत एवं एव ओंकार आत्मैव संविशत् यात्मनात्मानं य या एवं वेदा य एव वेदा ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवा वसिश्यते ओम शांतिः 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 सर्वे जना सुखिनो भवन्तु हरिः ओम्